इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी हरियाणायाः कुरुक्षेत्रे गुरु तेग बहादुर जी वर्यस्य 50-उत्तर-300तम बलिदानदिवसस्य स्मरणे विशिष्टकार्यक्रमे भागं भजति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य उत्तरप्रदेशस्य अयोध्यायां स्थितस्य श्रीरामजन्मभूमि मन्दिरस्य शिखरस्य उपरि धर्मध्वजारोहणं कृतम्। उक्तं च यत् अयं ध्वजः भारतीयसंस्कृतेः पुनर्जागरणं प्रदर्शयति। स्टेट बैंक ऑफ इंडिया इत्यस्य प्रतिवेदनस्यानुसारं 77 लक्षं यावत् अतिरिक्त वृत्त्यावसराणां सृजनं भविष्यति। अफगानिस्तानस्य खोस्त प्रान्तस्य आवासीय क्षेत्रे पाकिस्तानी सैनिकानाम् आक्रमणे 9 बालकैः सह 10 जनाः मृत्युमुपगताः। अपि च दक्षिण अफ्रीका दलेन प्रदत्तस्य 49,500 धावनाङ्कानाम् अनुसरणे गुवाहाटी नगरस्य बरसापारा क्रिकेट क्रीडाङ्गणे द्वितीयान्तिमस्य क्रिकेट निकष क्रीडायाः चतुर्थे दिने भारतं द्वितीयपार्यां 2 स्तोभाभ्यां हानौ 27 धावनाङ्कानि समर्जितवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी हरियाणायाः कुरुक्षेत्रे गुरु तेग बहादुर जी वर्यस्य 50-उत्तर-300तम बलिदानदिवसस्य स्मरणे विशिष्टकार्यक्रमे भागं भजति। कार्यक्रमस्यावसरे श्रीमोदी पूज्य गुरु तेग बहादुर वर्यस्य बलिदानदिवसस्य स्मारकरूपेण विशिष्टं मुद्रां प्रेष्य चिटिकां च विमोचितवान्। श्री गुरु तेग बहादुर जी ने सत्य, न्याय और आस्था की रक्षा को अपना धर्म माना और इस धर्म की रक्षा उन्होंने अपने प्राण देकर की। इस ऐतिहासिक अवसर पर भारत सरकार ने श्री गुरु तेग बहादुर जी के चरणों में एक स्मृति डाक टिकट और विशेष सिक्का भी समर्पित करने का सौभाग्य पाया है। यात्रावधौ प्रधानमन्त्री भगवतः श्रीकृष्णस्य पवित्र शङ्खस्य सम्माने परिकल्पितस्य नवनिर्मितस्य भवनस्य पाञ्चजन्यस्य अपि उद्घाटनं कृतम्। अस्मिन् अवसरे हरियाणा राज्यस्य राज्यपालः प्रोफेसर असीम कुमार घोषः, मुख्यमन्त्री नायब सिंह सैनी, हरियाणा सिख गुरुद्वारा व्यवस्थापन समितेः अध्यक्षः जगदीश सिंह झिण्डा च उपस्थिताः आसन्। गुरु तेग बहादुर वर्यस्य 350तमे हुतात्म दिवसस्य सम्माने केन्द्र सर्वकारः एकवर्षं यावत् कार्यक्रमम् आचरति। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य उत्तरप्रदेशस्य अयोध्यायां स्थितस्य श्रीरामजन्मभूमि मन्दिरस्य शिखरस्य उपरि धर्मध्वजारोहणं कृतम्। अनेन मन्दिर निर्माणकार्यस्य समाप्तेः सांस्कृतिक उत्सवस्य राष्ट्रिय एकतायाः च नूतनः अध्यायः प्रकल्पितः। अस्मिन् अवसरे प्रधानमन्त्रिणा उक्तं यत् अयं ध्वजः भारतीय संस्कृतेः पुनर्जागरणं प्रदर्शयति। सः अवदत् यत् अयं पवित्रः ध्वजः साक्ष्यरूपेण स्थितः भविष्यति यत् अन्ततो गत्वा सत्येन असत्यं पराजितम्। प्रधानमन्त्री अवदत् यत् लोकतन्त्रम् अस्य देशस्य कोशिकासु विद्यते। भारत लोकतंत्र की जननी है। लोकतंत्र हमारे डीएनए में है। तमिलनाडु के उत्तरी हिस्से में उत्तीर-मेरूर गांव है। वहां हजारों वर्ष पहले का एक शिलालेख है। उसमें बताया गया है कि उस कालखंड में भी कैसे लोकतांत्रिक तरीके से शासन व्यवस्था चलती थी, लोग कैसे सरकार चुनते थे। लेकिन हमारे यहाँ तो गुलामी की मानसिकता के कारण इस भारत की कितनी ही पीढ़ियों को इस जानकारी से भी वंचित रखा गया। सः अवदत् यत् केन्द्र सर्वकारः प्रत्येकस्य जनस्य कृते विशेषतः समाजस्य उपेक्षितवर्गस्य उन्नत्यै कार्यं कुर्वन् अस्ति। सः अवदत् रामः भेदभावं न करोति, सर्वकारः अपि अनेन एव भावेन अग्रे गच्छन् अस्ति। जब हम अपनी पहचान भूलते हैं तो हम स्वयं को खो देते हैं, और जब पहचान लौटती है तो राष्ट्र का आत्मविश्वास भी लौट आता है।
देश को आगे बढ़ना है तो अपनी विरासत पर गर्व करना होगा। अपनी विरासत पर गर्व के साथ साथ एक और बात भी महत्वपूर्ण है और वो है गुलामी की मानसिकता से पूरी तरह मुक्ति। प्रधानमन्त्रिणा उक्तं यत् अयोध्यायां राममन्दिरस्य औपचारिकपूर्त्या सहैव 500 वर्षाणां प्राचीनः सङ्कल्पोऽपि पूर्णः भवति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नूतनानां श्रमसंहितानां कार्यान्वयनेन अर्थव्यवस्थायां महती वृद्धिः भविष्यति। देशे निरुद्योगेषु अपि न्यूनता गमिष्यति। स्टेट बैंक ऑफ इंडिया SBI इत्यस्य प्रतिवेदनस्यानुसारम् अस्मिन् मासे 21 दिनाङ्के प्रवृत्ताः नूतनश्रमसंहिताः 3.1% यावत् निरुद्योगं न्यूनीकर्तुं शक्नुवन्ति, येन 77 लक्षं यावत् अतिरिक्तवृत्त्यावसराणां सृजनं भविष्यति। SBI इत्यनेन प्रतिवेदने उक्तं यत् अनेन श्रमशक्तौ औपचारिककरणस्य अंशः न्यूनातिन्यूनं 15% वर्धिष्यति, येन कुल औपचारिककर्मकराः वर्तमान अनुमानित अंशात् 4.6% 5.75% यावत् भविष्यन्ति। भारतस्य 56तमः अन्ताराष्ट्रिय चलच्चित्र महोत्सवः सुप्रसिद्ध अभिनेत्रे धर्मेन्द्र वर्याय भारतीय चलच्चित्रस्य कृते तस्य अपार योगदानाय सम्मानं कुर्वन् श्रद्धाञ्जलिं समर्पितवान्। चलच्चित्र निर्माता राहुल रवैलः तस्य योगदानं स्मरन् सः एकः प्रतिष्ठितः अभिनेता, असाधारण व्यक्तित्वः च उक्तवान्। कार्यं प्रति तस्य समर्पणम् उत्साहः च वर्णितवान्। श्री रवैलः मेरा नाम जोकर, बेताब इत्यादीनां चलच्चित्राणां हृदयस्पर्शी स्मृतयः अपि उक्तवान्। अफगानिस्तानस्य खोस्त प्रान्तस्य आवासीय क्षेत्रे पाकिस्तानी सैनिकानाम् आक्रमणे 9 बालकैः सह 10 नागरिकाः मृत्युमुपगताः। अफगानिस्तान सर्वकारस्य प्रवक्ता अवदत् यत् आक्रमणं प्रायः मध्यरात्रौ अभवत्। स्थानीयनिवासिनः गृहे आक्रमणानन्तरं सीमायां शत्रुता संवर्धनस्य आशंका पुनः वर्धिता। पूर्वम् अस्मिन् वर्षे अक्टूबर मासे पाकिस्तानदेशः काबुल, खोस्त, जलालाबाद, पक्तिका इत्येतेषु नगरेषु वायवीयाक्रमणं प्रारब्धवान्, येन अफगान तालिबान दलस्य प्रतीकारकार्याचरणं समारब्धम्। केन्द्रीय ग्राम विकास मंत्री शिवराज सिंह चौहानः अद्य नवदिल्ल्यां लैंगिक समानतायाः, महिला शक्तिकरणस्य च विषये राष्ट्रव्यापी अभियानस्य नई चेतना पहल बदलाव की इत्यस्य चतुर्थ संस्करणम् उद्घाटितवान्। सभां सम्बोधयन् श्री चौहानः महिलानाम् आर्थिक शक्तिकरणं महत्वपूर्णं वर्णितवान्। केन्द्रीय महिला बाल विकास मंत्री अन्नपूर्णा देवी अपि अस्मिन् कार्यक्रमे भागं भजितवती। सद्य एव कार्यान्वितानां श्रम संहितायाः परिष्काराणां विषये मन्त्रिणा उक्तं यत् नूतनानि परिष्काराणि महिलानां समानकार्याय समानं देयं, सुरक्षितकार्यस्थलानि, रात्रिकाले अपि सुरक्षितवातावरणानि च प्रदातुम् ऐतिहासिकं सोपानमस्ति इति। रक्षा राज्यमन्त्री संजय सेठः अद्य अवदत् यत् विगतेषु केषुचित् वर्षेषु राष्ट्रस्य पोतनिर्माणक्षेत्रं वर्धितम्। नवदिल्ल्यां समुद्र उत्कर्ष संगोष्ठ्यां प्रवदन् श्री सेठः समुद्र उत्कर्षं भारतस्य पोतनिर्माणक्षमतायाः उत्सवस्य प्रदर्शनस्य च महत्वपूर्णः कार्यक्रमः इति घोषितवान्। लोकसभाध्यक्षः ओम बिरला वर्यः यूनः संविधान निर्माणस्य प्रक्रियां तस्य मूलसिद्धान्तान् गहनतया अवगन्तुं तथा च भारतं विकसित राष्ट्रं निर्मातुं सक्रियरूपेण योगदानाय प्रार्थितवान्। श्री बिरला वर्यः अद्य जयपुरस्य एकस्मिन् निजविश्वविद्यालये संविधान दिवसस्यावसरे आयोजिते कार्यक्रमे सम्बोधयन् आसीत्। दक्षिणाफ्रीकादलेन प्रदत्तस्य 49.500 धावनाङ्कानाम् अनुसरणे भारतं द्वितीयपार्यां 2 स्तोभाभ्यां हानौ 27 धावनाङ्कानि समर्जितवान् इति वार्ताः।